अथ अष्टपञ्चाशत्तमोऽध्यायः। तुलाराशेः चित्रानक्षत्रस्य तृतीयचरणम्। शिव उवाच अयोध्या पुरतो देवी योजनत्रयदक्षिणे सुधर्मपुरविख्यातम् वसन्ति बहवो जनाः। तत्र वैश्यो वसत्येकः स्वकर्मनिरतः सदा धनाढ्यो रूपसम्पन्नो द्विजसेवासु तत्परः रतिदासेति विख्यातो विक्रयं कुरुते सदा दलाक्षीति समाख्याता तस्य पत्नी च स्वैरिणी पति न पूजये देवी रूपगर्ववशा तथा महिष्यो बह्व्यः सन्ति गावो विक्रयकारणात् महिषीपुत्रगाथश्च प्रत्यहं खलु जायते छागस्य विक्रयो नित्यं छागानां वध एव च गोपयेको महाप्राज्ञो धनार्ती स्वर्णसंयुतः तत्र यातो महादेवी वैश्यमित्रं हि बाल्यतः तस्य गेहे स्थितो गोपो धनधान्यसमन्वितः वैश्यपत्नी तदा देवी गोपं प्रति सदा भजत् एवं बहुगते काले तस्य गोपस्य वैमृतिः वैश्यगेहे महादेवी धनं गोपस्य यत् खलु वैश्येनैव तु तत्सर्वं धनं तस्य व्ययं कृतं ततः सर्वं वयो यातं वैश्यमृत्युरभूतदा गङ्गायां च विशालाक्षी पत्नी तस्य तथा मृता वैश्यस्याभूत् तथा स्वर्गो वर्षं 60,000 वैश्यपत्नी ततो देवी कर्दमे नरके गता 60 वर्षसहस्राणि भुक्त्वा नरकयातनां नरकान्निःसृता सा तु सर्पयोनिं तथा गता सर्पयोनिं ततो भुक्त्वा गङ्गायां मरणं खलु शूद्रं प्रति सदा स्नेहः ततः शूद्रात् तदाभवत् वैश्यस्वर्गफलं भुक्त्वा मानुषत्वं ततो गमत् धनधान्यसमायुक्तो रूपवानतिथिप्रियः बहुधनी गुणी ज्ञानी पुत्रकन्या विवर्जितः वैश्यस्य शूद्रजातित्वं पूर्वस्नेहफलं यतः पत्नी सा च समायाता पूर्वसम्बन्धकारणात् यतो द्रव्यं समाभुक्तं सर्वं शूद्रस्य वैशिवे ततश्चैव समुत्पन्नाः कन्या बह्व्यसुरेश्वरी महिषीपुत्रघाता च वायुरोगादयस्तथा स्वपतेर्वञ्चनं कृत्वा परपुंसीरथा यतः तस्मात् पुत्रस्य मरणं गर्भपातः पुनः पुनः अस्य शान्तिमहं वक्ष्ये शृणु देवी वरे नघे गृहवित्तषडंशेन पुण्यं कार्यं च यत्नतः वापि कूपतडागादि पथिमध्ये च कारयेत् शिवस्य पूजनं चैव शिवभक्तिमहर्निशम् नमः शिवाय मन्त्रं च 5,00,000 च जापयेत् जपं करोति वै प्राज्ञो ह्यथवा कारयेत् ततः पार्थिवं लक्षसङ्ख्याकं पूजयेत् च यथाविधि नमः शिवाय मन्त्रं तु सर्वपापप्रणाशनः देहान्ते मुक्तिदश्चैव मर्त्यलोके च कामदः हवनं कारयेत् देवी कुण्डे चैव प्रपूजयेत् चतुरस्रे विशालाक्षी तिलधान्यादितण्डुलैः ताम्रवर्णां ततो देवी गां दद्याद्विदुषे प्रिये निष्कमात्रं ततः स्वर्णं ब्राह्मणाय प्रदापयेत् एवं कृतेन सन्देहो व्याधिनाशो भवेद्ध्रुवम् पुत्रश्च जायते देवी पुनर्गर्भो न नश्यति काकवन्द्या पुनः पुत्रं प्रसूयेत न संशयः इति 850तमोऽध्यायः।